श्रीगणेशाय नमः श्रीगुरुभ्यो नमः श्रीमात्रे नमः ध्यानं भूमौ स्खलितपादानां भूमिरेवावलम्बनं त्वयि जातापराधानां त्वमेव शरणं शिवे शिवशक्त्या युक्तो यदि भवति शक्तः प्रभवितुम् न देवं देवो न खलु कुशलः स्पन्दितुमपि अतस्त्वाम् आराध्यां हरिहरभिरिञ्चादि रपि प्रणन्तुं स्तोतुं वा कथमकृत पुण्यः प्रभवति अविद्यानाम् अन्तस्थिमिरमिहिरद्वीपनगारी जडानां चैतन्यस्तबकम् करंद श्रुति झरी दरिद्रा जटाजूटमकुट वरत्रासत्राण स्फटिकघुटिक पुस्तककरा सकृन्नत्वा नत्वा कथमिवसता सन्निदधते मधुक्षीरद्राक्षा मधुरि मधुरि ఫణిత దేశం క్షేమంగా ఉండాలి ధర్మం రక్షింపబడాలి